श्री आदिवाराहि स्तोत्रम् नमोऽस्तु देवि वाराही जयिकारस्वरूपिणी जिवाभूमिरूपेण नमो भगवति प्रिये प्रोडास्तु वाराहि देवी त्वां तनमाम्यगम् जय वाराहि विश्वेसि मुख्यवाराहि दे नम मुख्यवाराहि वन्दे ध्व

स्वभक्तानां हि सर्वेषां सर्वकामप्रदे बाहोस्तम्भगरीवन्दे चित्तस्तम्भनिधे नमः चक्षुस्तम्भिं मुख्यस्तम्भिधे नमो नमः जगस्तम्बिनि वन्दे द्वाम्, जिग्वस्तम्बनकारिनी, स्तम्बनम् गुरु सत्रोनाम्, गुरुमे सत्रोनासनम्, सीक्रम् बस्यम् सगुरुदे, यो अग्नौ वासाप्मिके, दुष्टयरूपे त्वां शरणं सर्वदा भजे होमात्मके पदरूपेण जय आख्यानने शिवै देहि मे सकलान् कामा वाराहि जगदीष् नमो नमः इदमात्याननास्तोत्रं सर्वपापविनाशनम् पडेत्ये सर्वदा भक्त्या पादहैर्मुष्यते दधा शत्रभू नासं दुःखरोगा अपमृत्यव महता आयुष्यमाप्नोति अलक्ष्मीर्नास्यमाप्नुयात् इति श्री आदिवरागीस्तोत्रम्